चाम्पेयगौरार्धशरीरकायै कर्पूरगौरार्धशरीरकाय दम्मिल्लकायै च जटाधराय नमः शिवायै च नमः शिवाय कुङ्कुमचर्चितायै चितारजपुञ्जविचर्चिताय कृतस्मरायै विकृतस्मराय नमः शिवायै च नमः शिवाय जनकमणकङ्कणनो पुरायै पादाब्जराजद्भणिनो पुराय हेमाङ्गदायै भुजराङ्गदाय नमः शिवायै च नमः शिवाय विशालनीलोत्पललोचनायै विकासिपङ्केरुहलोचनाय समेक्षणायै विषमेक्षणाय नमः शिवाय च नमः शिवाय मन्दारमाला कलितालकाय कपालमालाङ्कितकन्दराय दिव्याम्बराय च दिगम्बराय नमः शिवायै च नमः शिवाय अम्भोधर श्यामलकुन्तलायै तटेत्प्रभाताम्रजटाधराय निरेश्वरायै निखिलेश्वराय नमः शिवायै च नमः शिवाय प्रपञ्चसृष्ट्युन्मुखलाशकायै समस्तसंहारकताण्डवाय जगज्जनन्यै जगदेकपित्रे नमः शिवायै च नमः शिवाय प्रदीप्तरत्नोज्वलकुण्डलायै स्फुरन्मापन्नगभूषणाय शिवान्विताय च शिवान्विताय नमः शिवाय च नमः शिवाय ये तत्पठे यो भक्त्या समान्यो भुवि दीर्घजीवी प्राप्नोति सौभाग्यमनंतकालम् भोयाच दातस्य समस्तसिद्धिः भोयाच दातस्य समस्तसिद्धिः इति श्रीमशङ्कराचार्यकृत हर्दनारीश्वरस्तोत्रम्